व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। आद्यन्तौ टकितौ इति सूत्रस्य व्याख्यानम् अधुना प्रचलति। पूर्वदिने तत्र विचारः सञ्जातः यत् अत्र यत् टित्करणं वर्तते तस्मिन् विषये तत्र आक्षेपः आगतः यत् यद्यपि तावत् अत्र एतत् शक्यते वक्तुं इह तु कथं लुङ् लङ् लृङ् षुडुदात्तः इति यत्र शक्यम् उदात्तग्रहणेन अकारो विशेषयितुम्। बलाद्यर्थात्कस्येड् बलादेः अत्र आर्धात्कस्येड् बलादेः इति सूत्रमस्ति, क्षन्तव्यं जनः। अत्र इड् विषये विचारः कृतः यत् अत्र बहुभिः निर्देशः इकारः टः आदि यस्य इति इट् एवं रूपेण समाधानं तत्र दत्तम्। एवमेव तत्र अट् विषये समाधानं भवितुमर्हति यत्र अडागमः भवति लुङ् लङ् लृङ् षुडुदात्तः इत्यत्रापि, किन्तु तत्र भाष्यकारः आक्षिपति एवं भूते समाधाने यतोहि अत्र अकारः उदात्तः भवति एतस्य किं समाधानं स्यात्। अत्र अशक्यम् उदात्तग्रहणेन अकारः विशेषयितुं। कथम् अशक्यः? तत्र अह अकारः ट आदिर्यस्य एवं भूतः अंग भवतु, यतोहि अंगस्य इति तत्र अधिकारः वर्तते। तत्र अकारः तु स्यात्, यथा क्री धातुः अत्र लङ् लकारः अडागमः आक्री लङ् इति भवेत्, किन्तु अत्र उदात्तता कस्य स्यात् चेदुच्यते लुङ् लङ् लृङ् षुडु उदात्तः अत्र अट् उदात्तः इति लिखितं वर्तते, तेन अकारः उदात्तः भविष्यति। अत्रोच्यते एवं नास्ति। यद्यपि अकारः आदि उदात्तः भवति तर्हि कश्चन दोषः न आपत्यति, तथापि अत्र विचार्यते अकारः आदिः यः वर्तते सः उदात्तः भवितुमर्हति न वा, अयमपि विचारः करणीयः वर्तते। अत्र भाष्यकारः कथयति अंगस्य उदात्तत्वं प्रसज्येत, अंगम उदात्तं स्यात्। तर्हि अंगम उदात्तं स्यात् इत्युक्ते किम् अत्र दोषः? एतत् समाधानं कैयटः वदति यतोहि अंगस्य इति षष्ठी वर्तते, अतः अत्र अलोन्त्यस्य इति परिभाषसूत्रस्य प्रवृत्तिः स्यात्। तो अंगस्य यः अन्त्यः सः उदात्तः स्यात्।
तर्हि एवं सति अंगस्य अन्त्यः कः भवति? तर्हि यदा लकारस्थाने तिवादी प्रत्ययः क्रियन्ते तर्हि ते प्रत्यय एव स्युः। तो प्रत्यय घटकः अच् यः वर्तते सः उदात्तः स्यात्। अयं दोषः। भाष्यकारः एतस्य समाधानं वदति। नैष दोषः त्रिपदोऽयं बहुव्रीहि। अत्र वाक्ये एव उदात्तग्रहणेन अकारः विशेष्यते। तत्र वाक्ये एव उदात्तग्रहणेन अकारः एव विशेषितः स्यात्। कथम्? अकारः उदात्तः ट आदिर्यस्य इति अट् एवं रूपेण त्रिपद बहुव्रीहि अत्र वर्तते। अडुदात्तः इत्यर्थे अकारः उदात्तः आदि अस्य। अत्र प्रश्नः भवति, भवतु नाम अत्र अकारस्य उदात्तं स्यात्, किन्तु यः त्रिपदः बहुव्रीहि अत्र कथितः अकारः उदात्तः आदि यस्य, किम् अयं विग्रहः समीचीनः वर्तते वा? प्रश्नः भवति कथं समीचीनः नास्ति? तत्र कारणमित्थं वर्तते यत् विशेषणं पूर्वं भवति, विशेषं पश्चात् भवति। अत्र उदात्त शब्दः विशेषणवाची, अकार शब्दः विशेष्यवाची। तर्हि उदात्तः अकारः आदि यस्य एवं रूपेण बहुव्रीहि समासस्य विग्रहः कार्यः। अकारः उदात्तः आदिर्यस्य इति विग्रहस्तु न भवितुमर्हति। तर्हि भाष्यकृतः यः एवं भूतः विग्रहः स साधुरस्ति न वा इत्यपि कश्चन विचारः करणीयः भवति। एतस्य समाधानं कैयटः वदति। विशेषणस्यापि उदात्तस्य सौत्रत्वात् निर्देशस्य परिनिपातः। यद्यपि उदात्त शब्दः विशेषण शब्दः वर्तते, अतः एतस्य पूर्वनिपातः करणीयः स्यात् उदात्तः अकारः आदि यस्य एव रूपेण। तथैव भाष्यकारेण अकारः उदात्तः आदि यस्य इति यः विग्रहः कृतः वर्तते, तत्र सौत्रत्वात् तस्य परिनिपातः। विग्रहेपि एवं रूपेण तत्र सूत्रेपि तथा। लुङ् लङ् लृङ् क्षुड् उदात्तः अडुदात्तः इति लिखितं वर्तते। अत्रापि उदात्त शब्दः पश्चात् वर्तते। लुङ् लङ् लृङ् क्षु अत्र लुङ् लङ् लृङ् क्षु तत्र क्षु दात्ताट् इति स्यात्। अत्र दात्ताट् अत्र अड् उदात्तः इति नास्ति, उदात्तः अट् इति करणीयम्। अत्र अड् उदात्तः इति लिखितं वर्तते इत्यापि तथा। तो अत्र कैयटस्य यत् कथनं वर्तते, विशेषणस्यापि उदात्त सौत्रत्वात् निर्देशस्य परिनिपातः इति कुत्र कथनमिदं तत्र साधु भवति? यतोहि अत्र सौत्रात् इति कथनं वर्तते, तेन सूत्रे एव एषः विषयः। सूत्रस्य एव तत्र स्वरूपम् आदाय अत्र भाष्यकारोऽपि अकारः उदात्तः आदिः यदेव रूपेण तत्र अर्थं कृतवान्। तेन सौत्रात् इत्यत्र अडुदात्तः इत्यत्र सौत्रत्वात् प्रणिपातः वक्तुं शक्यते। एतस्य समाधानं नागेशभट्टः अपि सम्यक्तया विदधाति। एवं च तत्समानार्थक वृत्तौ अपि अकार विशेषणत्वं सुलभमिति भावः।
अर्थात् सूत्रे यदा तादृशं स्यात् तर्हि उदात्तस्य वृत्तौ अपि अकारस्य उदात्तता विषये अकार विशेषणत्वं तत्र उदात्ते स्यात् इत्यर्थः। एवं वक्तुं बहुमर्हति। अधुना यद्यपि अयं विचारः सञ्जातः, किन्तु आड्जादीनाम् इति विषये उसको विचारः भवितुमर्हति। अयमपि विषयः विचारणीयः वर्तते। अतएव भाष्यकारः आक्षिपति यत्र तर्हि अनुवृत्त्या एतद् भवति आड्जादीनाम्, अर्थात् उदात्त ग्रहणस्य अनुवृत्तिः आड्जादीनाम् इति सूत्रेऽपि भवति। अत्र कथं स्यात् यत्र तर्हि अनुवृत्त्या एतद् भवति आड्जादीनाम्, अत्र कथं विचारः स्यात्? कुत्र अर्थात् उदात्त शब्दस्य योगः स्यात्? अत्र तु बहुव्रीहि न भवितुमर्हति। लुङ् लाङ् लृङ् षुडुदात्तः इत्यत्र तु अणुदात्तः इति पठितः वर्तते, तेन तथा बहुव्रीहि कर्तुं शक्यते। किन्तु आड्जादीनाम् इत्यत्र यत्र यः उदात्तः अनुवर्तते तत्र तु अङ्गस्य यः अन्तः तस्यैव उदात्तता स्यात्। आट् इत्यस्य उदात्तता कथं स्यात् इति प्रश्नः। भाष्यकारः एतत् समाधानं ददाति। वक्षत्येतत् वस्तुतः आड्जादीनाम् इति सूत्रं नमाङ् योगे इति सूत्र व्याख्यावसरे प्रत्याख्यातः वर्तते। यदा प्रत्याख्यातः वर्तते तर्हि तत्र एतस्य विचारस्य प्रश्न एव न उदेति। तत्र प्रत्याख्यान प्रकारः तत्र वार्तिकमस्ति। अजादीनामटा सिद्धं वृद्ध्यर्थमिति चेदटः अस्वपो हसतीत्यत्र धातो वृद्धिमटः स्मरेत् पररूपं गुणेनाटः ओमांगो रुसि तत्समं छन्दोर्थं बहुलं दीर्घ इणस्त्योरन्तरङ्गतः। एवं रूपेण श्लोकवार्तिकं तत्र समागतं वर्तते। अर्थात् आड्जादीनाम् इति सूत्रस्य आवश्यकता नास्ति। अड् विधाने नामपि संभवं वर्तते। यथा अत्र भूधातोः लङादि लकारेषु सत्सु तत्र अडागमः होतेन अभवत्, अभूत्, अभविष्यत् इत्यादि रूपाणि भवन्ति। क्री धातुः अपि तथैव भवन्ति। अकरोत्, अकार्षीत्, अकरिष्यत् इत्यादि। ये तत्र अजादयः धातवः सन्ति। यथा अस धातुः वर्तते। आसीत्, आस्ताम्, आसन्। अभूत्, अभूताम्, अभूवन्, यतोहि तत्र भू आदेशः भवति। एवमेव तत्र लुङ् लकारे भवति। अन्यः कश्चन यः धातुः यथा अतसा तत्त्वगमने तत्र आत इति भवति। आतत्। एवं रूपेण एवमेव तत्र आतीत् इति स्यात्, आतिष्यत् इति स्यात्। तत्र कथं स्यात्? यतोहि यदा आडागमविधीयते तदा आड्जा तत्र आटश्च इति सूत्रेण वृद्धौ सत्यां तादृशं रूपं सिद्ध्यति। अत्र सवर्णदीर्घेण भवितुमर्हति इत्यपि वक्तुं शक्यते। किन्तु सवर्णदीर्घस्य यदा प्राप्तिर्भवति तदा अतो गुणित सूत्रेण पररूपस्य प्राप्तिर्भवति तर्हि पररूपं स्यात्। तस्य आपत्ति भवतु। एवं यथा एध धातुः वर्तते अत्रापि पररूपं स्यात्। तो पररूपे सति तत्र तादृशस्य रूपस्य सिद्धि कथं भवितुमर्हति इति एवं भूतः प्रश्नः तत्र समागतः। तस्य समाधानमपि तत्र दत्तं वर्तते। अजादीनाम् इटः सिद्धवृत्तिं चेदटः अस्वपो हसतीत्येव
धातो वृद्धिमटः स्मरेत् एवं रूपेण तत्र जातम्। अर्थात् वृद्ध्यर्थं चेत् आटः विधीयते तर्हि अटो वृद्धिं वक्ष्यामि इति वक्तुं शक्यते। तर्हि अटो वृद्धि उच्यते तर्हि अस्वपः हसति इत्यादौ अपि भवितुमर्हति। तो तदा उच्यते धातौ परे अटः वृद्धिं वक्ष्यामि। धातौ परे अटः वृद्धिर्भवति। एवं भूतः तत्र कश्चन विचारः तत्र विहितः यत्र आड्जादीनाम् इति सूत्रं तत्र प्रत्याख्यातं भवति। तस्य प्रत्याख्यानस्य सम्यक् विचारः तु तस्य सूत्रस्य व्याख्याने भविष्यति। अधुना केवलं भाष्यदृष्ट्या विचारः भवति किमत्र करणीयम्। अतः अत्र उदात्तग्रहणस्य या आशंका सा निरस्ता अनेन भाष्यव्याख्यानेन जायते। किन्तु इयं काचन अरुचिः भवत्येव। अतएव भाष्यकारः अथवा इत्यादिना तत्र भिन्नं स्वरूपं स्थापयति। अथवा यत्तावदयं सामान्येन उपदेष्टुं शक्नोति तत्तावद् उपदिशति प्रकृतिं ततो बलाद्याधातुकं ततः पश्चात् इकारं तेन अयं विशेषेण शब्दान्तरं समुदायं प्रतिपद्यते। अर्थात यह सिद्धान्तः पूर्वं भाष्यकारेण कथितः अनागमकानां सागमकाः आदेशाः भवन्ति। स एव विषयः अत्र प्रतिपाद्यते भगवता भाष्यकारेण। तत्र कथयति प्रतिपादयति यावत् तावदहं सामान्येन उपदेष्टुं शक्नोमि तावत् उपदिशति। किम् उपदिशति? पूर्वं प्रकृतिम् उपदिशति, ततः बलादि आर्धातुकम् उपदिशति, अर्थात् बलादि आर्धातुकः प्रत्ययः भवति। अनन्तरम् आर्धातुकस्य बलादि इत्यादि सूत्रैः तत्र इडागम रूपं तत्र इकारं भवति। तेन अयं विशेषेण शब्दान्तरं समुदायं प्रतिपद्यते। बलाद्याधातुकम् अत्र इकारादि बलाद्याधातु विकारादि बलार्धातुकं तत्र सम्पत्ते इडागमेन अर्थात् अनागमकानां सागमकाः आदेशाः भवन्ति तत्र एवं वक्तुं शक्यते। तेन अयं विशेषेण शब्दान्तरं समुदायं प्रतिपद्यते। शब्दान्तरं कथं? तद्यथा अत्र लौकिक व्यवहारेण तत्सर्वं सम्पादयति। यदा एकं द्वन्द्वस्य वाक्यं भवति खदिर बुर्बुरयोः अत्र प्रसंगः, तत्र प्रयोगः वर्तते खदिर बुर्बुरौ गौरकाण्डौ सूक्ष्मपर्णौ। खदिरस्य वृक्षः कीदृशः भवति? बुर्बुरस्य वृक्षः कीदृशः भवति? किं तस्य स्वरूपं वर्तते? तदा भाष्यकारः लोक प्रचलितं यद्वाक्यं खदिर बुर्बुरौ गौरकाण्डौ सूक्ष्मपर्णौ एतत्र उदाहृतवान्। अर्थात् खदिर बुर्बुरयोः यौ वृक्षौ तत्र गौरकाण्डौ तेषां तत्र वृक्षस्य याः शाखाः सन्ति तासां शाखानां वर्णः गौरः भवति। सूक्ष्मपर्णौ तयोः पत्राण्यपि तत्र सूक्ष्माणि अर्थात् लघूनि भवन्ति। एवं रूपेण उभयोः कथनं वर्तते। उभयोः कथनस्य सत्त्वात् तत्र उभयोः पार्थक्यं कथं स्यात् इति कृत्वा ततः पश्चात् तत्र उल्लिखितं वर्तते कण्टकवान् खदिरः। खदिर वृक्षे तत्र कण्टकाः भवन्ति। तो अनेन कथनेन
कंटकवान इति कथनेन अनेन विशेषेण तत्र खदिरः द्रव्यांतर स्वरूपं लभते। ते भाष्यकारः कथयति ततः पश्चादाह कंटकवान खदिर इति तेन असौ विशेषेण द्रव्यांतरम समुदायं प्रतिपद्यते। अर्थात साम तत्र उभयोः तत्र वैशिष्ट्यं भवति। अयं विषयः तत्र कैयटेन प्रतिपादितः। कैयटः कथयति कंटकवान खदिर इत्युक्ते दिव्रांतरम खदिरं प्रतिपद्यते, न तत्र कंटकाः तदानीम् आरोप्यन्ते, प्रतिपादनोपाय एव अयम्। तत्र खदिरे कंटकाः भवन्ति एव, अतः कंटकत्वं तत्र न आरोप्यते, अपि तत्स्वरूप प्रतिपादनाय एव अयम् तत्र वाक्य प्रयोगः संजातः कंटकवान खदिर इति। अयमपि विग्रहः तत्र विचारः अत्र नागेशभट्टेनापि विहितः वर्तते। पतंजलि मते गुणसमुदायस्य द्रव्यत्वात् इति भावः तत्र यथा गौरकाण्डत्वादिनः खदिरी प्रसक्तां बुर्बुर्बुद्धिं कंटकवान इत्यनेन निर्वर्त्य खदिर बुद्धि स्थाप्यते, तथा इहापि सामान्येन उपदेशात् सर्वत्र तब्य बुद्धौ प्रसक्तायाम् इडबोधक विशेषेणागमत्व बोधनाद्वारैव तब्य बुद्धौ विषये इतब्य बुद्धि स्थाप्यते। विशेषण विशिष्टा बुद्धि तत्र भवति इति इडागमस्य स्वरूपं जायते अनागमकानां सागमकादेश इत्यस्य तात्पर्यं भवति। तादृशी बुद्धिः भवति। एवं रूपेण समाधानं तत्र दत्तम्। भाष्यकारः पुनः अपि तत्र विचारान्तरं प्रस्तौति। तत्रैव अनागमकानां सागमका आदेश इति विषयम् आदाय एव, अथवा एतया आनुपूर्व्या अयं शब्दान्तरम् उपदिशति प्रकृतिं ततो बलादि आर्धातुकं ततः पश्चात् इकारं यस्मिंस्तस्य आगम बुद्धिर्भवति। यस्मिंस्तत् इकारे, यतो प्रकृति प्रत्ययो तु भवतः एव, इकारस्य यत् स्वरूपं तत्र आगच्छति इडागमत्वेन तत् यस्मिन् भवति तस्मिन् इकारे, तर्हि तत्र आगम बुद्धिर्भवति। एवमेव एतत् स्वरूपम् इत्थं तत्र प्रतिपादितवान्। अत्रापि आक्षिपति वार्तिककारः टकितो आद्यन्त विधाने प्रत्यय प्रतिषेधः। अत्र किञ्चित् विचारणीयं वर्तते। यद् भाष्यकारः आगम विषये शब्दानां नित्यत्वात् आगमस्य वर्णांतर उपजन रूपत्वात् शब्दा नित्यत्ववादस्य हानिं दृष्ट्वा अनागमकानां सागमकाः आदेशा भवन्ति इति कृत्वा तस्य समाधानं पूर्वं विहितं यदासीत् तस्मिन् विषये एव वदति। अत्रापि तत्र यथा अत्र भूतव्य इति वर्तते, तत्र भूतव्य इति स्थाने इडागमे सति भूयितव्य इति भवति, गुणाधिकारे सति भवितव्यम् इति रूपं जायते। तो तत्र इकारे आगम बुद्धिर्भवति, अत्र बुद्धिर्भवति। तात्पर्यमिदं तत्र तादृशं विधानं न भवति। अत्र एवं रूपेण अनागमकानां सागमकाः आदेशाः इति विषयः विचारितः सिद्धान्तितश्च। अतएव तस्मिन् विषये काचन शंका नास्ति। किन्तु
आगम भिन्न स्थले अर्थात प्रत्यय विषय यत्र टकारः इत्कृतः वर्तते ककारः इत्कृतः वर्तते सः प्रत्ययो पिट्लित् भवति कित् भवति। तत्र प्रत्ययस्य कुत्र विधानं स्यात् तथा टित् प्रत्ययः प्रकृतेः आदिः स्याद् वा अन्ते वा स्यात् यः कित् वर्तते सः एवं भूतः कुत्र स्यात्। अतएव विचारयति भाष्यकारः टकितोः आद्यन्त विधाने प्रत्यय प्रतिषेधः अर्थात यत्र टित् प्रत्ययस्य कित् प्रत्ययस्य विधानं भवति तस्मिन् विषये आद्यन्तो टकितो इति सूत्रं न प्रवर्तते व्यवस्थायै इति कश्चन विचारः आगच्छति। टकितोः आद्यन्त विधाने प्रत्ययस्य प्रतिषेधो वक्तव्यः प्रत्ययः आदिः अन्तो वा मा भूत् एवं भूतः प्रत्ययः उदाहरणाय कः टितः वर्तते कितः वर्तते। भाष्यकारः तत्र सूत्रद्वयं स्मरति। चरेष्टः आतोनुपसर्गे कः चरेष्ट इतर टकारः टित् वर्तते तर्हि सः टित् टौ प्रत्ययः आदौ भवेत् प्रकृतेः। आतेनुपसर्गे कः इत्यत्र क प्रत्ययः अत्र ककारस्य संज्ञा भवति तो कित्वात् अयं क प्रत्ययः प्रकृतेः पश्चात् भवतु। तो अत्र कथं समाधानं स्यात् एतस्मिन् विषये। भाष्यकारः वार्तिकरीत्या समाददाति परवचनात् सिद्धः परवचनात् प्रत्ययः आदि अन्तो वा न भवति। परवचनात् इत्यस्य किं तात्पर्यम् यतो हि प्रत्ययः परश्च एवं भूतौ एवं भूते अधिकार सूत्रे एते भवतः तो तेन आटश्च तत्र आद्यन्तो टकितौ एवं भूतानि सूत्राणि तत्र विहाय अत्र वचन सामर्थ्यात् अत्र प्रत्ययः परः एव भवति आदिः अन्तो वा न भवति। अन्तः इत्युक्ते अन्त्यावयव समुदाय घटकः या अन्त्यावयवः तस्य स्थाने न भवति। आदिः इत्युक्ते अपि तथैव। अतएव एवं भूतं समाधानम् अत्र दत्तं वर्तते। पुनः अपि तत्र विचारः भवति परवचनात् सिद्धमिति चेत् नापवादत्वात् अर्थात प्रत्ययः परश्च इति यत् कथनं वर्तते तेन सर्वेपि प्रत्ययाः प्रकृतेः परः तदवयवाश्च भवन्ति। अतएव परवचनात् सिद्धमिति चेत् नापवादत्वात् इति अग्रे कथनं वर्तते। परवचनात् सिद्धमिति चेत् तन्न किं कारणवादत्वात् अवादोऽयं योगः तत्र अयं योगः अर्थात् इदं सूत्रं यत् वर्तते आद्यन्तौ टकितौ इति तेन अत्र एतस्य प्रवृत्तिरत्र न स्यात् परवचनात् अर्थात् प्रत्ययः परस्य इति सूत्र तत्र अधिकाराभ्यां सूत्राभ्याम् अयं विचारः भवति परवचनात् प्रत्ययः आदिः अन्तो वा न भवति। अग्रे विचारः भवति परवचनात् सिद्धमिति चेत् न अपवादत्वात्
अर्थात परवचनेन इति सिद्धं चेत् तन्न किं कारण बाधत्वाच्च। इदं सूत्रम् अपवादस्वरूपं वर्तते। अतः स्वविषये अन्यानि सूत्राणि प्रबाध्य अनेन सूत्रेण आदौ एव कार्यं जायते इति एवं भूतः विचारः कश्चन समागतः वर्तते। अग्रे तत्र भाष्यकारः विचारयति परवचनासिद्धिमिच्छेत् न अपवादत्वात्। परवचनासिद्धिमिच्छेत् तन्न किं कारण अवादत्वात्। अपवादो अयं योगः। आद्यन्तटुकिति सूत्रम् अपवाद सूत्रम् तेन स्वविषये अन्यानि सूत्राणि प्रबाध्य तत्र स्वयमेव तत्तत् कार्यं करोति इति तस्य तात्पर्यम्। अपवादो अयं योगः। तद् यथा विदुचोन्त्यात् परः इत्येष योगः स्थाने योगत्वस्य प्रत्ययपरत्वस्य चापवादः। षष्ठीय स्थाने योग इत्यस्यापि अपवादः भवति, प्रत्ययपरश्च अनयोरपि अपवादः भवति। तेन अन्त्यात् तत्र अचः घटकः घटितः यः समुदायः, अन्त्याच् घटितः यः समुदायः इति तस्य तात्पर्यं भवति। तस्मात् तत्र नु विधानम् अचा मध्ययन्तः तस्मात् परः, अर्थात् अन्त्यात् शब्दात् परः तत्र नु विधानं भवति। एवं रूपेण तत्र समाधानं दत्तमस्ति। तो षष्ठीय स्थाने योगः इत्यस्य प्रत्ययपरत्वस्य च अपवादः भवति। भाष्यकारः एतस्मिन् विषये एतत् समाधानं भवतः शोभनं नास्ति, विषमः उपन्यासः। युक्तं तत्र यदनवकाशं मित्करणं स्थानयोगत्वं प्रत्ययपरत्वं च बाधते इह तु पुनरुभयं सावकाशम्। अर्थात मिचोन्त्यात् परः इति सूत्रं तत्र यतो हि अनवकाशं भवति कृत्वा तच्चरितार्थं भवति। वित्करणं तत्र स्थानयोगत्वं प्रत्ययपरत्वं च तत्र भवति, तस्य बाधात्र करणीयः। कथम् इह तु पुनः उभयं सावकाशम्। एतस्मिन् विषये तत्र टित् अपि तत्र चरितार्थं भवति, कित् अपि चरितार्थं भवति। तस्य तु स्थितिरेव तादृशी नास्ति। पुनः कथम् अवकाशस्य कथनं वर्तते। अतएव इह तु पुनः उभयं सावकाशम्। तत्रोच्यते को अवकाशः टित् करणस्य अवकाशः टितः इति ईकारः यथा स्यात्। तो टित् करणस्य टित् पदानां टेरे सूत्रेण टे तत्र इकारः भवति इति तत्र टित् करणस्य अवकाशः टितः इति वर्तते। तो अत्र ईकारः यथा स्यात्। कित् करणस्य अवकाशः कित् इति वर्तते। इत्याकार आतुलिप् किट्च इति सूत्रेण। अत्र टितः इत्युक्ते आत्मपदानां टेरे इति अत्र एतस्य विचारः भवति। अतः उभयोः तत्र चारितार्थः भवति। कित् करणस्यापि तत्र उभयत्र। तो कित् करणस्य अवकाशः किति, अर्थात् किङ्गिति च इत्यकार लोपो यथा अच्छा किति इति आकार लोपो यथा स्यात्। किति सूत्रेण तत्र आकारस्य लोपस्य स्थितिः स्यात्। एवमेव अत्र तत्र विचारः भवति यत् प्रयोजनानां तद् वक्तव्यं यन्नियोगतः स्यात्। यदि चायं नियोगतः परः स्यात् ततः एतत् प्रयोजनं स्यात्। कुतो न खलु एतत् टित् करणाच्च परो भविष्यति इति न पुरादि इति कित् कारणाच्च परो भविष्यति इति न पुनः अन्त इति प्रश्नः भवति तत्र। अर्थात् तत्र प्रयोजनं तदेव वक्तुं शक्यते यन्नियोगतः तत्र तादृश विचारः भवति।
तत्र यस्मिन् कस्मिन् काले न भवति, प्रायः सर्वत्र भवति। तो प्रयोजनं तद्वक्तव्यं यत् नियोगतः स्यात्। यदि चायं नियोगतः परः स्यात् ततः एतत् प्रयोजनं स्यात् प्रत्यापरस्य इत्यस्य। कुतो न खलु एतत् ठित्करणाच्च परो भविष्यति इति। ठित्करणात् इति कथं भवति, न पुनः आदि भवेत्, ठित्करणाच्च परः भविष्यत् न पुनः अन्त इति। एतस्य किं तात्पर्यम्? एतत् सर्वं विषयं समादधाति भाष्यकारः। टितः खल्वपि एष परिहारः। अतः टितात्मदानां टेरे इत्यत्रापि टितः अपि अयं एष परिहारः भवति। यत्र नास्ति संभवः तत्परश्च स्यात् आदिश्च। यत्र नास्ति संभवः, यत्रार्थ यत्र तत्र संभवः नास्ति तादृशः विचारः, तर्हि परश्च स्यात् आदिश्च स्यात्। अर्थात तत्र परावयवः भवेत् आद्यवयवः भवेत् इति चिन्तनं। कितस्तु अपरिहारः, कित विषये तत्र अपरिहारः वर्तते। अस्ति संभवः यत् परश्च स्यात् अन्तश्च। परमपि भवितुमर्हति अन्तेपि भवितुमर्हति इति विचारः गच्छति। तत्र अग्रे विचारः भवति तत्र को दोषः, तत्र दोषः कः भवति। भाष्यकारः समादधातु उपसर्गे गोः किः, अत्र आद्योः प्रध्योः नोङ् धातु इति प्रतिषेधः प्रसज्येते। तो नोङ् धातु अत्र प्रतिषेधः भवति, आद्योः प्रध्योः। अत्र कीदृशः विचारः अत्र वर्तते, पूर्वोक्तं विचारणीयम्। अत्र अयं विषयः समागतः, तत्र विचारः अयमेव वर्तते यत् उत्सर्गे गोः इत्यत्र आदधाति प्रदधाति इति तत्र विग्रहे आङ् पूर्वक प्रपूर्वक अत्र यः धातुः धा धातुः उत्सर्गे गोः की सूत्रेण तत्र की प्रत्यय कृते सति आदि शब्दः प्रधि शब्दः भवति। तत्र ओस्भक् प्रत्यये यणि सति आद्योः प्रध्योः इति रूपं तत्र जायते। अत्र किं भवति, अत्र यः स्वर विचारः अत्र जायते सः अत्रापि प्रसज्येते। तत्सर्वं तत्र समाधातुम् अयं विचारः आगतः। तत्र कथयति टितश्चापि अपरिहारः, अर्थात् टित विषयेपि अपरिहारः नास्ति। स्यादेव हि अयं टित्करणात् आदि न पुनः परः। अथवा इत्थं वक्तुं शक्यते टित्करणात् अयम् आदि भवति परः न भवति। किन्तु एतत् समाधानं पूर्वरीत्यापि भवितुं यथा पूर्वं प्रतिपादितम् आसीत्। इत्थम् अत्र टितश्चापि अपरिहारः स्यादेव यत् टित्करणात् आदि न पुरा। टित्करणस्य भूतः परिहारः स्यात् यत् सः आदिः एव टित् भवति, परः न भवति, न च अन्ते भवति। क्व तर्हि इदानीम् इदं स्यात् टितः ईकारः भवति इति। अर्थात् अयं सम्प्रत्ययः ज्ञानं कथं भवति, यत् टितः ईकारः भवति, टितात्मदानां टेरेस् एत्वं भवति, अन्यत्र ईकारः भवति टितः। कथं स्यात्? भाष्यकारः कथयति यः उभयवान् वर्तते। उभयवान् इत्यस्य किं तात्पर्यम्? अर्थात् यत्र टित्वमपि वर्तते कित्वमपि वर्तते तेषां समाधानं कथं स्यात्। यथा तत्र गापोष्टक् इति उपलक्षणं वर्तते, गोपाय इति। अत्र समाधानं कीदृशं स्यात्? एतस्य विषये पुनः अपि वार्तिकं प्रस्तौति
भाष्यकार सिद्धं तु षष्ठ्यधिकारे वचनात् यत् सिद्धं वर्तते कथं षष्ठ्यधिकारे वचनात् षष्ठ्यधिकारे अयं योगः कर्तव्यः आद्यन्तौ टकितौ षष्ठी निर्दिष्टस्य एवं रूपेण सूत्रस्य स्वरूपं स्यात् तत्र षष्ठी निर्देशः तत्रैव आद्यन्तौ टकिति सूत्रं प्रवर्तते तत्र प्रत्ययविधायकेषु सूत्रेषु गापोष्टक या अन्य भूताः प्रयोगाः प्रत्ययाः तत्तत् प्रयोगेभ्यः विधीयन्ते तेषां समाधानं कथं स्यात् सिद्ध तथा उच्यते सिद्धमेतत् कथं षष्ठ्यधिकारे वचनात् षष्ठ्यधिकारे कथनं वर्तते षष्ठ्यधिकारे अयं योगः कर्तव्यः अन्तर्टक्तो षष्ठीनिर्दिष्टस्य अर्थात् भाष्यकारेण चिन्तितम् एतं वर्तते एतस्य व्याख्यानं तत्र प्रस्तौति पुनरपि अग्रे वार्तिककारः आद्यन्तयोर्वा षष्ठ्यर्थत्वात् तदभावे असंभवः प्रत्ययः अत्रोच्यते आद्यन्तयोर्वा षष्ठ्यर्थत्वात् तदभावे षष्ठ्यभावे असंप्रत्ययः यतो हि आद्यन्तयोः एव षष्ठ्यर्थत्वात् अत्र कार्यं विधीयते यदा षष्ठ्यभावः तदा असंप्रत्ययः असंप्रत्ययः एतस्य किं तात्पर्यम् अर्थात् असंप्रत्ययः इत्यस्य तत्र निर्भ्रांत स्वरूपं ज्ञानस्य न भवितुमर्हति इत्यर्थः अत्र कथम् आदि वा अन्तो वा न भविष्यति अथवा आदि न स्यात् अन्तो वा न स्यात् किं स्वरूपम् एतस्य तिष्ठेत् अत्र भाष्यकारः पुनः अपि आक्षेपति युक्तं पुनः यत् शब्द निमित्तकः नामार्थः स्यात् नानर्थ निमित्तकेन नाम शब्देन भवितव्यम् अर्थात कथम पुनः यत् शब्द निमित्तकः नामार्थः यत् शब्द निमित्तकः नामार्थकः भवति तो न अर्थ निमित्तके नाम शब्देन भवितव्यम् अत्र केवलं शब्देनैव तत्र तादृशं स्वरूपं न स्थापनीयम् अपितु तद्विचार सहैव कार्यं करणीयम् भाष्यकारः कथयति यद्यपि शब्द निमित्तकः नामार्थः इति तत्र आक्षेप विषयकते शब्द निमित्तकः नामार्थः अर्थात नामार्थेन केवलं शब्दस्य ग्रहणं भवति अर्थ निमित्तकत्वेन तस्य प्रयोगः न भवति शब्दस्य भाष्यकारः कथयति एवं नास्ति अर्थ निमित्तकः एव शब्दः तत्कथम् आद्यन्तौ षष्ठ्यर्थौ अर्थात यत्र षष्ठीनिर्देशः एते प्रयोगाः भवन्ति तो आद्यन्तौ षष्ठ्यर्थौ न चात्र षष्ठीं पश्यामः अत्र षष्ठी न दृश्यते ते मन्यामहे आद्यन्तौ एव अत्र न अस्तः केवलम् आदौ अन्ते वा न भवतः तयोरभावे षष्ठ्यपि न भवति तयोरभावे अर्थात आद्यन्तयोरभावे षष्ठ्यपि न भवति एवं कृत्वा अर्थनिमित्तकं स्वरूपम् एतस्य आदाय अत्र यः टित् वर्तते साद्य अव्यवत्वेन प्रवर्तते यः कित् वर्तते स अन्त्यावयवत्वेन प्रवर्तते एवं भूतं व्याख्यानम् एतस्य सूत्रस्य सम्पन्नम् अधुना अपरं सूत्रं तद्वदेव वर्तते मिदचोन्त्यात् परः अचां मध्ये योन्त्यः तस्मात् परः तस्यैवान्तावयवो मित् स्यात् तस्यैव अर्थात् समुदायस्यैव अन्त्यावयवः मित् भवति एवं रूपेण एतस्य सूत्रस्य तत्र वृत्तिस्वरूपं वर्तते अत्र भाष्यकारः सम्यक्तया पूर्वरीत्यैव विचारयति मिदचोन्त्यात् परः किमर्थमिदम् उच्यते चेत् सूत्रस्य आवश्यकता एका वर्तते भाष्यकारः तत्र वार्तिकद्वारा
समादधाति मिदचोन्त्यात् परः इति स्थानि प्रत्ययापवाद स्थान प्रत्यापवाद इदं सूत्रं कीदृशं वर्तते मिदचोन्त्यात् परः अचाम्यध्ये योन्त्यः स परः तस्मात् परः तस्यैवान्तावयः मित् स्यात् एवं रूपेण तत्र समाधानं जातं वर्तते। अधुना स एव विचारः अत्रापि आगच्छति यत् मिदचोन्त्यात् परः इति स्थान पर प्रत्ययापवादः मिदचोन्त्यात् परः इत्युच्यते स्थाने योगत्वस्य प्रत्ययपरत्वस्य च बाधः षष्ठीय स्थाने योग इत्यस्य अपि बाधः भवति प्रत्ययः परश्च अनयोः अपि अबाधः भवति तेन सर्वान् प्रबाध्य तत्र निर्दिष्टः स्थाने तत्कार्यं विधीयते। स्थाने योगत्वस्य तावत् कुण्डानि वनानि पयांसि यशांसि एतानि उदाहरणानि दत्तानि सन्ति। यतो कुण्ड शब्दात् जस् विभक्तौ सत्याम् अत्र जसा शीशान् इत्यत्र शी आदेशः नुमि दीर्घे च कृते सति कुण्डानि वनानि भवन्ति। अत्र पयः शब्दः अत्रापि तथा पयः शब्दात् अत्र बहुवचने बहुत्ववीक्षां प्रथमा बहुवचने तत्र झी प्रत्ययः भवति। तत्र झी तत्र झकारस्य इत्संज्ञालोपे कृते नुमागमे सति तत्र कुण्ड न नि कुण्ड वन अ नि इति भवति। अत्र सवर्ण दीर्घे कृते सति कुण्डानि सर्वनामस्थाने च सम्बुद्ध इति सूत्रेण यतो हि शी सर्वनामस्थाने इति शी इत्यस्य सर्वनामस्थान संज्ञा भवति तेन सर्वनामस्थाने च सम्बुद्धि सूत्रेण दीर्घे कुण्डानि वनानि इत्यादि प्रयोगाः सिद्धाः भवन्ति। एवमेव पयांसि यशांसि इत्यस्य अनयोरपि तत्र सिद्धिर्भवति। प्रत्ययपरत्वस्य अत्र उदाहरणं भवति यशांसि तत्र पयांसि इत्यर्थः प्रत्ययः दत्तं वर्तते भिनत्ति छिनत्ति अत्र भिदधातुः छिदधातुः अत्र यदा नुम् भवति अश्नं भवति प्रश्नम् अत्र नम् इति अवशिष्टं जायते। अत्रापि नुडागमे कृते सति अश्नम् इति कृते सति भिनद ति छिनदति इति जायते। अनन्तरं तत्र दकारस्य चर्त्वे सति भिनत्ति छिनत्ति इति जायते। अत्र श्नम पयांसि यशांसि कुण्डानि वनानि इत्यत्र तु नुम् वर्तते तस्येतानि प्रत्ययपरत्वस्य च अपवादं तया बाधित्वा तादृशः विचारः भवति। यशांसि पयांसि इत्यत्रापि नुम् भवति प्रत्ययपरत्वं मत्वा तेन वनानि यशांसि पयांसि इति जातम्। पयांसि यशांसि एवं रूपेण अत्र विचारः आगतः। अग्रे एवमेव तत्र विचारः भवति भवेदिदं युक्तम् उदाहरणं कुण्डानि वनानि इति यत्र न संभव यत् अयम् अचः अन्त्यात् परश्च स्यात् स्थाने च। अत्रात्र तु अन्त्यात् अचः अन्त्यः अचः एव स एव वर्तते कुण्डघटकः डकार घटकः अकारः वन इत्यत्र न घटकः अकारः तस्मात् परः तस्यैव अन्तावयवः मित् तत्र भवति। किन्तु यत्र सकारान्तः पयस् इति शब्दः यशस् इति शब्दः सकारान्तः वर्तते तत्र कथं स्यात् तदा उच्यते अस्ति हि संभवः यत् अयम् अचः अन्त्यात् परश्च स्यात् स्थाने च। अत्र संभवः वर्तते यत्र अचः अन्त्यात् परः स्थाने भवितुमर्हति तत् स्थाने भवितुमर्हति। अत्र पुनः भाष्यकारः कथते एतदपि युक्तम् अर्थात कथनपि युक्तं प्रतिभाति। कथं नैव ईश्वरः आज्ञापति नापि धर्मसूत्रकारः पठन्ति असंभवे
अबाधै उत्सर्गावध्यन्तम् अर्थात कुत्रापि शास्त्रे एवं विचारः नास्ति, न कस्यचित् श्रेष्ठपुरुषस्य आज्ञा वर्तते यत् तत्र असंभवे अबाधे उत्सर्गावध्यन्ताम् इति। अर्थात असंभवे अबाधे उत्सर्गावध्यन्ताम् एवं काचन तत्र न तु राजाज्ञा वर्तते न तु धर्मसूत्रकाराणां वचनं वर्तते। किं तर्हि लौकिकोऽयं दृष्टान्तः इदं सर्वं लोकेनैव सिद्धं वर्तते। यतो लोके तादृशः विचारः वर्तते। कथं लोके? लोके हि सत्यपि संभवे बाधनं भवति, अर्थात् संभवेपि बाधनं भवति। यथा दधि ब्राह्मणो दीयतां तक्रं कौण्डिन्याय। यद्यपि अत्र कौण्डिन्यः यद्यपि ब्राह्मणः वर्तते तर्हि ब्राह्मणत्वेन दधिदानस्य पात्रं भवति। अत्र कथम् इति वर्तते, तदा उच्यते सत्ये संभवे दधिदानस्य तक्रदानं निवर्तकं भवति। यद्यपि सत्य सर्वमपि संभवं, तथापि दधिदान कर्म किया कर्मणि या क्रिया वर्तते सा तत्र तक्रदान निवर्तते। यद्यपि अत्र कौण्डिन्याय अपि पूर्वं दधि दत्वा अनन्तरं तक्रदानम् अपि भवितुमर्हति, तथापि यतो हि सर्वेभ्यो ब्राह्मणेभ्यो दधि दीयताम् अनन्तरं तक्र कौण्डिन्याय, तो अत्र कौण्डिन्याय यत् कथनं तक्रदानं वर्तते तद्दानम् अपवादत्वात् दधिदानं बाधते। एवमेव अत्रापि सत्यपि संभवे दधिदानस्य तक्रदानं निवर्तकं भवति। एवं यापि सत्यपि संभवे अचाम अन्त्यात् परत्वं षष्ठी स्थान योगत्वं बाधिष्यते। अत्रापि अचाम अन्त्यात् परत्वम् अपि बाधते, षष्ठी स्थान योग इत्यस्य अपि बाधकः भवति। एवं भूतः विचारः अत्र समागतः। अनेन ज्ञायते यत् अबाधत्वादेव अत्र तादृशी प्रवृत्ति एतस्य सूत्रस्य भवति। अग्रेपि एतस्य विचारः भूयान् वर्तते। तत्र श्वः एतस्य विषये वयं चिन्तनं करिष्यामः। अत्र अद्य विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।